अश्विन् महोदयस्य अनुवादः अस्ति खलु? आम् आचार्य हा, अस्मि। अस्तु, प्रारम्भं करोतु, अनुवादस्य प्रारम्भं करोतु। श्रीगुरुभ्यो नमः। सभायाः अध्यक्षं भीमसेनाचार्य अहं नमस्करोमि। तथा मम गुरुवर्यान् श्रीनिधि आचार्यमपि अहं नमस्कारं करोमि। तथा सभायाः सर्वेषामपि अहं नमस्कारं करोमि। मम नाम अश्विन् नागराज इति। अहं बेङ्गळूरुनगरे वसन् अस्मि। अद्य अहं वाल्मीकिरामायणस्य बालकाण्डस्य प्रथमसर्गस्य एकषष्टितम तथा द्विषष्टितम श्लोकस्य अनुवादं यथाशक्ति करोमि। रामाय वेदितं सर्वं प्रणयात् दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति। इदानीं पदविभागः। चकार सख्यं रामेण प्रीतः च एव अग्निसाक्षिकं ततः वानरराजेन वैरानुकथनं प्रति। रामाय आवेदितं सर्वं प्रणयात् दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति। इदानीं पदस्वरूपं वदामि। चकार डुक्रङ्करणे धातोः लिट्लकारे प्रथमपुरुष एकवचनं। सख्यं कारान्त नपुंसकलिंग द्वितीया विभक्ति एकवचनं। रामेण कारान्त पुल्लिंग तृतीया विभक्ति एकवचनं। प्रीतश्चैव अग्निसाक्षिकम्। अत्र प्रीतः च मध्ये विसर्गसन्धिः भवति। विसर्गस्थाने तालव्यषकारः भवति। च एव चैव अत्र वृद्धिसन्धिः भवति। एव अग्निसाक्षिकम् एवाग्निसाक्षिकम् अत्र सवर्णदीर्घसन्धिः भवति। प्रीतः प्रीन् प्रीतौ धातोः ता प्रत्ययान्तशब्दः प्रथमविभक्ति एकवचनं। च इति अव्ययम् एव इति अव्ययम्। अग्निसाक्षिकम् अग्निः एव साक्षी यस्य तत् अग्निसाक्षिकं तम् अग्निसाक्षिकम्। तम् अग्निसाक्षिकं भवति वा? तत्तु भवति। अग्निसाक्षिकम् इति कस्य विशेषणम्? अग्निसाक्षिकम् इति सख्यं सख्यस्य विशेषणं। सख्यं कस्मिन् लिङ्गे वर्तते? नपुंसकलिङ्गे एव। तर्हि किं भवेत्? अग्नि एव साक्षी यस्य तत्। अग्निसाक्षिकं तत् अग्निसाक्षिकम् इति वदन्तु। तम् इति मा वदन्तु। तत् अग्निसाक्षिकम् इति भवति। अग्नि एव साक्षी यस्य तत् अग्निसाक्षिकम्। नपुंसकलिङ्गम् अस्ति खलु? तत्तेतानि तत्तेतानि। तत् अग्निसाक्षिकम्। नपुंसकलिङ्ग द्वितीया विभक्ति एकवचनं शब्दः। ततो वानरराजेन मध्ये ओकारादेश सन्धिः भवति। ततः इति अव्ययम्। वानरराजेन अत्र वानराणां राजा वानरराजः तेन वानरराजेन अकारान्त पुल्लिंग तृतीया विभक्ति एकवचनं शब्दः। वैरानुकथनम् अत्र वैरस्य अनुकथनं वैरानुकथनं। वैरानुकथनं नपुंसकलिङ्गः द्वितीया विभक्ति एकवचनं शब्दः। प्रति इति अव्ययम्। रामाय वेदितं रामाय प्लस आवेदितं सवर्णदीर्घसन्धिः भवति। सर्वं अकारान्त सर्वनाम शब्द नपुंसकलिङ्ग प्रथम विभक्ति एकवचनं। प्रणयात् अकारान्त पुल्लिङ्ग पंचमी विभक्ति एकवचनं। दुःखितेन दुःखत क्रियायां धातोः ता प्रत्ययान्त शब्दः
अकारान्त पुल्लिङ्ग तृतीया विभक्ति एकवचनं शब्दः च इति अव्ययम् प्रतिज्ञातं च अत्र प्रतिज्ञातं प्लस च भवति प्रति उपसर्गपूर्वकात् ज्ञा अवबोधने धातोः ता प्रत्ययान्त शब्दः अकारान्त पुल्लिङ्ग प्रतिज्ञातं अकारान्त नपुंसकलिङ्ग प्रथम विभक्ति एकवचनं शब्दः च इति अव्ययम् रामेण अकारान्त पुल्लिङ्ग तृतीया विभक्ति एकवचनं शब्दः तथा इति अव्ययम् वालिवदं वालिनः वदः वालिवदः तं वालिवदम् अकारान्त पुल्लिङ्ग द्वितीय विभक्ति एकवचनं शब्दः प्रति इति अव्ययम् इदानीं तात्पर्यं वदामि अस्मिन् श्लोके वाल्मीकि महर्षिः रामस्य तथा सुग्रीवस्य मित्रत्वस्य आरम्भं वर्णयति तथा रामस्य वालिवधार्थं क्रियमाणः प्रतिज्ञामपि वर्णयति पूर्वस्मिन् श्लोके रामः तस्य वृत्तान्तं विशेषतः सीतायाः अपहरणस्य वृत्तान्तं सुग्रीवाय वदति तत् श्रुत्वा सुग्रीवः बहु रामस्य अमृततुल्य वचनं श्रुत्वा बहु सन्तोषः भवति तदा सुग्रीवः अग्निं साक्षिकं कृत्वा रामेण सह मित्रत्वं करोति तदनन्तरं सुग्रीवः तस्य तथा वालिनः वैरत्वस्य कारणं वदति सुग्रीवः बहु दुःखितेन तस्य भार्यायाः अपहरणस्य तथा सर्वमपि रामाय वदति सुग्रीवः बहु स्नेहात् एतत् सर्वं रामाय वदति तत् श्रुत्वा रामः अहं वालिनः वधं करोमि इति प्रतिज्ञां करोति श्रीकृष्ण सम्यक् अवगतं समीचीनं सख्य रूपाणि वदतु सख्यशब्दस्य रूपाणि सख्यशब्दस्य सख्यं सख्ये सख्यानि सख्यं सख्ये सख्यानि सख्येन सख्याय सख्यात् सख्यस्य सख्ये सख्यैः सख्यानां सख्येषु सख्ययोः सख्याभ्यां सख्येभ्यः समीचीनं चकार इत्यस्य रूपाणि वदतु चकार चक्रतुः चक्रुः समीचीनं मध्यमपुरुषे किं भवति न पाठितम् एवम् अस्तु भवता परिचयं कारयतु परिचयं न करितुम् उत्तमं परिचयः उक्तः बेङ्गळूरुनगरे वसन्ति कुत्र वसन्ति बेङ्गळूरुनगरे विद्यापीठ समीपे कत्लिगुप्पे स्थले वसन् अस्मि समीचीनम् धन्यवादः आचार्य